ओम अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषि श्री सीता देवता अनुष्टुप् छंदः सीता शक्तिः श्रीमत् हनुमान् कीलकम् ध्यानम् ध्यायेदाजानुबाहुं द्रुतशरधनुषं बद्धपद्मासनस्तम् पीतं वासोवसानं नवकमलधलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूडसीतामुखकमलविलल्लोचनं नीरधाभं नानालङ्कारधीप्तं ददतमुरुजटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसां महापातकनाशनं ध्यात्वा नीलोत्फलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतूनतनुर्पानिं पाणिन्नक्तञ्चरान्तकं स्वलीलया जगत्प्रातुम् आविर्भूतमजं विपुं रामरक्षां पटेत् पापग्नीं सर्वकामधाम् शिरो मे राघव पा भालं दशरतात्मज कौसल्येयो दृशौ पा विश्वामिप्रियश्रुति घ्राणम मकत्राता मकत्रता मुखम सौमित्रिवत्सल जिह्वां विद्यानिति पा कंटम भरत वि स्कंधौ दिव्यायुध भुजौ बग्नेशकाक करौ सीतापति पा हृदय मध्यं पातु करध्वंसीनाविम्जाम्बवदाश्रयः सुग्रीवेशः कटीपातु सक्तिनीहनुमत्प्रभुः ऊरूरगूत्तमः पातु रक्षः कुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्गे दशमुकान्तकः पातौ भीषणः शीतः पातु, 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 पातु रामोऽ किलं वपुः एतां रामफलोपेतां रक्षां यः सुकृती पटेत् सचिरायुःसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणोच्छद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो नरिप्यतेर्पापैर्भुक्तिं च विन्दति जगच्छैत्रैकमन्त्रेण ना रामनाम्नाभिरक्षितम् यंठे धारय तस्कर सिद्धय वज्रपंजरनादम यो स्मरेत स्मरे अव्यायताचे जयम आदि यता स्वप्ने रामरक्षा मंहर तता लिखितात प्रबुद्ध बुधकौशिक आराम कलवृक्षाण विरामस्कलापदा अभिरामस्त्रिलोकानां रामः श्रीमांसनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्ढरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ धान्तौ प्रतापसौ ब्रह्मचारिणौ पुत्रौ दशरथास्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्ये सर्वसत्त्वानां श्रेष्ठे सर्वधनुष्मताम् रक्षकुला निहन्तारौ उत्रायेतान नो रघुत्तमौ आत्य सच्चत अंशा विशुष्प्रशा संगिनौ रक्षनाय मम राम लक्ष्मण वकृतपति सदैव गच्छतां सन्नत्कवची कड्गीचा पभान दरो युवाम् गच्छन् मरोदरानिश्च रामपातु स लक्ष्मणः रामोधाचरति शूरो लक्ष्मणानुचरो भली राघुतस्थ पुरुषः भरपूर न कौसलये यो रघुत्तमः वेदांत वेद्यो यज्ञेशः पुराल जानकी वल्लभ श्रीमान प्रमेय पराक्रमः इत्येतानि जपेन नित्यं भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं संप्राप्नोति न संशयः रामं धूर्वाधरश्यामं पद्माक्षं पीतवाससं स्तुवन्तिनामभिर्तिर्व्यैर्नते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं श्यामलं शान्तमूर्तिं वन्धे लोकाभिरामं रघुकुलतिलकं राघवं रावनारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम श्रीराम रामभरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे दयालुः नान्यं नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपत्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूधमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाकां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामम् श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानामर्जनं सुखसम्पदाम् तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो राजमनिः सदा विजयते रामम् रमेशम् भजे रामेण विहता निशाचर चमो रामाय तस्मै नमः रामान्नास्ति परायणम् परतरम् रामस्य दास्योऽस्यहम् रामो चित्तलयः सदा भवतु मे भो राम मामुद्धरः श्रीराम राम रामेति रमे रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेतीरमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेतीरमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकमुनिविरचितम् श्रीरामरक्षास्तोत्रं सम्पूर्णम्